येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौतागिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इदानीं कल्याणी अस्ति वा? आम् महोदय। कल्याणी अस्ति वा? आम् आम् महोदय। हा इदानीं वदतु, श्रूयते वा? आम् श्रूयते महोदय। हा मीनातेर्निगमे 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 देर्गुणः निदेर्गुणः निदेर्गुणः जुसि च जुसि च जुसि च सार्वधातुकार्धधातुकयोः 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 जाग्रो विचिन् विचिन्नलिङ्सु जाग्रो विचिन्नलिङ्सु जाग्रो विचिन्नलिङ्सु पुगन्तलघूपधस्य च पुगन्तलघूपधस्य च पुगन्तलघूपधस्य च नाभ्यस्तस्याचिपिति सार्वधातुके नाभ्यस्तस्याचिपिति सार्वधातुके नाभ्यस्तस्याचिपिति सार्वधातुके भूसुवोस्तिङि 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 तो वृद्धिर्लुकि हलि उतो वृद्धिर्लुकि हलि उतो वृद्धिर्लुकि हलि ऊर्णोतेर्विभाषा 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 गुणोपृक्ते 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 नः इम तृणः इम तृणः इम ब्रुव ईट ब्रुव ईट ब्रुव ईट यंगोवा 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 तुरुस्तु संयमः सार्वधातुके तुरुस्तु संयमः सार्वधातुके तुरुस्तु संयमः सार्वधातुके अस्तिसिचोपृक्ते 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 बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि रुदश्च पञ्चभ्यः रुदश्च पञ्चभ्यः रुदश्च पञ्चभ्यः अड्गार्ग्यगालवयोः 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 अधःसर्वेषाम् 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 अतो दीर्घो यै अतो दीर्घो यै अतो दीर्घो यै सुपि च सुपि च सुपि च बहुवचने झल्येत् बहुवचने झल्येत् बहुवचने झल्येत् ओसि च ओसि च ओसि च आङि चापः आङि चापः आङि चापः सम्बुद्धौ च सम्बुद्धौ च सम्बुद्धौ च अम्बार्थनद्योर्ह्रस्वः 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 ह्रस्वस्य गुणः ह्रस्वस्य गुणः ह्रस्वस्य गुणः जसि च जसि च जसि च ऋतोऽङि सर्वनामस्थानयोः ऋतोऽङि सर्वनामस्थानयोः ऋतोऽङि सर्वनामस्थानयोः घेर्णिति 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 आण्नद्याः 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 याडापः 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 सर्वनाम्नस्याढ्रस्वश्च
सर्वनाम्नस्याढ्यस्वश्च भाषा द्वितीया तृतीयाभ्याम विभाषा द्वितीया येराम नद्याम नीभ्यः येराम नद्याम नीभ्यः येराम नद्याम नीभ्यः इदुभ्याम इदुद्भ्याम इदुद्भ्याम उत उत औत औत अच्छगेह अच्छघेः अच्छघेः आंगोना स्त्रियाम आंगोना स्त्रियाम आंगोना स्त्रियाम धन्यवाद धन्यवाद।